नमस्कारः, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् दूरदर्शन वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। निर्वाचन घोषणया सार्धमेव प्रधानमन्त्री नरेंद्र मोदी स्वलक्ष्य साधनरतो अभूत्। प्रधानमन्त्री अद्य दक्षिणवर्ती भारतस्य त्रिषु राज्येषु निर्वाचनपरं प्रचारे अस्ति। प्रधानमन्त्री अद्य सर्वादौ तेलंगानायाः जगतियाले निर्वाचनपरां जनसभां सम्बोधयिष्यति। तत्पश्चात् सः कर्णाटकं गमिष्यति, यत्र सः शिमोगायां जनसभां प्रकृत्य भाजपादलस्य प्रत्याशिभ्यः समर्थनं याचिष्यते। एतदनन्तरं प्रधानमन्त्री तमिलनाडु गमिष्यति। अत्र सः कोयम्बटूरे एकं पथप्रदर्शनमपि करिष्यति। निर्वाचनरणे एकतः एनडीए दलं स्वपक्षं दृढीकरोति, अपरतः विपक्ष घटाबन्धनं दलानि युक्तानि अपि इदानीमपि हृदा नैव युक्तानि इति आभाति। ह्यः यदा मुम्बईनगरे कांग्रेस दलस्य नेतुः राहुल गान्धिनः भारत समायोजन न्याययात्रायाः समापनपरा सभा आचरिता, अपरतः मञ्चे फारूक अब्दुल्ला, तेजस्वी यादवः, उद्धव ठाकरे, महबूबा मुफ्ती, डीएमके दलस्य नेता स्टालिन सदृशाः विभिन्न दलानां नेतारः सम्मिलिताः, किन्तु समाजवादी दलस्य नेता अखिलेश यादवः न लक्षितः। अखिलेशः कथितवान् यत् सः निर्वाचनपराभिः सज्जिताभिः व्यस्तः आसीत्, तत्र नोपस्थितः अस्ति। एतन्मध्ये एव अद्य विपक्ष घटबन्धन घटकदलेषु आसनवण्टने दिल्ल्याम् उपवेशनं सम्भवति। लोकसभा निर्वाचनस्य दिनाङ्कस्य घोषणया सहैव राजनीतिकदलानि प्रत्याशिनां चयनप्रक्रियायां तीव्रीभूतानि। लोकसभायाः अवशिष्टासनेषु प्रत्याशिनां नाम्नः चयनाय भाजपादले उपवेशनानि आरब्धानि। अद्य उत्तरप्रदेश भाजपा कोर ग्रुप इत्यस्य समूहस्य नेतृभिः सह दलस्य शीर्षनेतॄणाम् उपवेशनं भविष्यति, यस्मिन् उत्तरप्रदेशस्य अवशिष्टासनेषु प्रत्याशिनां नाम्नि विचारः भविष्यति। भाजपादलम् उत्तरप्रदेशे निषाद पार्टी, सुभासपा, अपना दल, अनुप्रिया पटेल, आरएलडी इत्येतानि दलानि सम्मिल्य निर्वाचनरणे सन्ति। निर्वाचनायोगेन सर्वोच्च न्यायालयस्य पञ्जीयनेन शनिवासरे लब्धम् इलेक्टोरल बॉन्ड इत्येतस्य पुनर्नवीनीकृतं रूपं सर्वसम्मुखीकृतम्। मार्च मासस्य 15 दिनाङ्कस्य आदेशानुसारं निर्वाचनायोग इयं सूचना नवीनीकृतरूपेण सार्धं 17 दिनाङ्कस्य सायं 5 यावत् सर्वसम्मुखी कर्तव्या आसीत्। आयोगाय पञ्जीयनरूपमिदम् आङ्कीयरूपेण लब्धम्। नवीनस्य एतस्य दिनाङ्कस्य श्रेण्याः तत्सङ्ख्याकस्य भारतीय स्टेट बैंक इत्येतस्य कोषागारस्य शाखायाः प्रापणदिनाङ्कस्य आगमनदिनाङ्कस्य च सूचनाः सन्ति। न्यायालयाय इयं सूचना 19विंशत्युत्तर-2000 त्रयोविंशत्युत्तर-2000 च लब्धा आसीत्। इलेक्टोरल बॉन्ड इत्येतस्य वैधता विषयक श्रवणकाले न्यायालयेन 23-2000 सितंबर मासं यावत् राजनीतिकदलेभ्यः लब्धदानस्य सूचना याचिता आसीत्। तत्रैव निर्वाचनायोगाय आगतसूचनायाम् इलेक्टोरल बॉन्ड इत्येतन्माध्यमेन डीएमके दलाय 5.650 कोटि रूप्यकाणि लब्धानि, यत्र लॉटरी किंग सेंटियागो मार्टिन्स फ्यूचर गेमिंग इत्येतेन 9.5 कोटि रूप्यकाणि सम्मिलितानि सन्ति। स्टार्टअप इत्याख्यः महाकुम्भः अद्यारभ्य नवदिल्ल्याः भारतमण्डपे आरभते। बुधवासरं यावत् एतस्मिन् कार्यक्रमे नवाचारस्य नैके प्रकोष्ठाः भविष्यन्ति। महाकुम्भस्य उद्देश्यः पूंजीपतिनः निवेशकान् च भारतीयव्यापारेण सह संयोजनमस्ति। स्टार्टअप महाकुंभे 1,000 नवाचाराः, 1,000 निवेशकाः, 5,000 भाविनः उद्यमिनः, 40,000 आगन्तुकाः भागग्रहणं करिष्यन्ति। एतस्मिन् अवसरे 34 डीप टेक स्टार्टअप नवाचारकाः नेस्कॉम पवेलियन इत्यत्र स्वीय नवाचारान् प्रदर्शयिष्यन्ति। दिल्ल्याः मुख्यमन्त्रिणे अरविंद केजरीवालाय प्रवर्तन निदेशालयस्य वारद्वयम् आह्वानं। दिल्ली जल परिषद संबद्ध प्रकरण विषये अद्य आहूतः। प्रवर्तन निदेशालयेन वस्तुतः दिल्लीगत मद्यनीति भ्रष्टाचार प्रकरणे प्रेषिताधिसूचनाक्रमस्य अवहेलना विरुद्धं याचिका तत्र प्रस्तुता आसीत्। परं ध्येयास्पदमस्ति यत् साम्प्रतमपि न्यायिक प्रकरणं निरन्तरं चलायमानम् एव भवेत्।
अथ प्रवर्तननिदेशालयस्य अन्वेषणकार्यमपि निरन्तरं चलति इति। वस्तुतः प्रवर्तननिदेशालयस्य केजरीवालं परिपृच्छार्थं तं दिल्ली जलप्रकरणे मद्यनीतिप्रकरणे च मार्च मासस्य 21 दिनाङ्के पुनः आहूतवान् अस्ति। निर्वाचनायोगेन लोकसभा निर्वाचनस्य 4 च राज्येषु विधानसभा निर्वाचनस्य घोषणायाः पश्चात् आदर्शाचारसंहितायाः प्रभावी कार्यान्वयनाय दिङ्निर्देशाः प्रवर्तिताः। निर्वाचनायोगः केन्द्रीय सचिवाय समस्त राज्यानां मुख्य सचिवेभ्यः मुख्य निर्वाचनाधिकारिभ्यश्च पत्रं लिखित्वा उक्तवान् यत् भित्तिचित्राणि विज्ञापनानि एवंविध समस्त प्रकारक सामग्रीं च 24 होरासु वारयेयुः। रेलवे संस्थात्रेभ्यः सर्वयान संस्थात्रेभ्यः एवंविध सार्वजनिक स्थलेभ्यः च राजनीतिक विज्ञापन युक्तानि सर्वाणि अनधिकृत विज्ञापनानि प्रचारपत्राणि 48 होरासु वारयेरन्। निज संपत्तौ प्रदर्शितानाधिकृत राजनीतिक विज्ञापनानि 72 होरासु वारयेरन्। आयोगः स्पष्टीकृतवान् यत् केनापि राजनीतिकदलेन प्रत्याशिना च निर्वाचनप्रचाराय प्राशासनिक वाहनानां प्रयोगे पूर्णरूपेण प्रतिषेधः स्यात्। अन्तर्जालीय प्रकाशित सामाजिक संचारपटलेषु प्रशासनस्य उपलब्धि ज्ञापकेभ्यः विज्ञापनेभ्यः सर्वथा अनुमतिः न स्यात्। मुख्य निर्वाचनाधिकारी जनपद निर्वाचनाधिकारिणः च एवंविध विज्ञापनेषु रोधाय त्वरितं कार्यान्वयनं कुर्युः। निर्वाचनाधिकारी राज्य प्रशासनस्य विभागानाम् अन्तर्जालफलकेभ्यः राजनीतिक कार्यक्रम चित्राणि सद्यः अपवारयेयुः। निर्वाचन आयोगः एतदपि उक्तवान् यत् विधानसभा निर्वाचनपरेषु राज्येषु समस्या निवारणाय एकं दूरभाषाह्वान केन्द्रमपि स्थाप्यते। मतदातृ जागरूकतायै दूरदर्शन आकाशवाणी चलचित्रगृह प्रशासनिक पटलैः कार्यक्रमाः प्रसारयेरन्। राष्ट्रीय स्वयंसेवक संघस्य अखिल भारतीय प्रतिनिधि सभायाः उपवेशनं नागपुरे सम्पन्नताङ्गतम्। मार्च मासस्य 15 दिनाङ्कात् आयोजिते एतस्मिन् उपवेशने 2023-24 संघकार्यस्य समीक्षा आगामी वर्षस्य संघकार्ययोजनायां चर्चा अभवत्। अत्र श्रीराममन्दिरतः राष्ट्रीय पुनरुत्थान प्रति इत्याख्येन प्रस्तावमाध्यमेन सामाजिकजीवने श्रीरामस्य आदर्शान् प्रतिष्ठापयितुं सर्वप्रकारकाणि वैमनस्यानि समापयितुं समरसतायुतसमाजस्य निर्माणाय सङ्कल्पः स्वीकृतः। प्रतिनिधिसभायां सरसङ्घचालकः डॉक्टर मोहन भागवतः, सरकार्यवाहः दत्तात्रेय होसबोलेः सह सरकार्यवाहः अथ च 45 प्रान्तानां 1500 प्रतिनिधयः सम्मिलिताः अभवन्। श्री राम जन्मभूमि और उस पर एक मंदिर, यह भारत के सभ्यता का प्रतीक है, संस्कृति का प्रतीक है। श्री राम भारत के सिविलाइजेशनल सिंबल है। राम मंदिर इस देश की अस्मिता का प्रतीक है। यह बार बार सिद्ध हुआ है और 22 जनवरी के पौष शुक्ल द्वादशी के कार्यक्रम इसको पुनः सिद्ध करके दिखाया है। राष्ट्रीय स्वयंसेवक संघस्य सरकार्यवाहः दत्तात्रेय होसबोले उक्तवान् यत् संघस्य शताब्दी वर्षाय अपि अखिल भारतीय प्रतिनिधि सभायाः उपवेशने नैके महत्वपूर्ण निर्णयाः स्वीकृताः। संघ के शताब्दी वर्ष के निमित्त हमने जो संगठनात्मक दृष्टि से कार्य विचार किया है वह कार्य के विस्तार के, हम पूर्ण मंडल, पूर्ण खंड के और पूर्ण नगर के एक लक्ष्य लेकर चले हैं। एक खंड में डेवलपमेंट ब्लॉक जो है विकास खंड, उसमें जितने भी मंडल है उन सभी मंडलों में संघ के कार्य किसी न किसी रूप से शाखा अथवा मिलन, नित्य शाखा अथवा साप्ताहिक मिलन, यह होना चाहिए। ये हमारा संकल्प है। हम अगले 1 वर्ष में इसको पूरा करने के लिए सब प्रकार के प्रयत्न करने वाले हैं। भारतीय भाषा समितेः दिल्ली विश्वविद्यालयस्य च संस्कृत विभागस्य संयुक्त तत्त्वावधाने रविवासरे मार्च मासस्य 17 दिनाङ्के सरल मानक संस्कृत कार्यशालायाः आयोजनम् अभवत्।
कार्यशालायाः उद्घाटनसत्रस्य मुख्यातिथिः मिराण्डा हाउस महाविद्यालयस्य प्रधानाचार्य डॉक्टर विजयलक्ष्मी अध्यक्षरूपेण च संस्कृतविभागस्य अध्यक्षः प्रोफेसर ओमनाथ विमिलिः उपस्थितः आसीत्। एतस्याः संयोजनकार्यं डॉक्टर धनञ्जय कुमाराचार्यः कृतवान्। प्रथमसत्रस्य विशेषवक्ता राष्ट्रीय संस्कृत विश्वविद्यालयस्य मुक्तस्वाध्यायपीठस्य निदेशकः डॉक्टर रत्नमोहन झा किमर्थं सरलमानकसंस्कृतम् इति विषये चर्चां कृतवान्। कार्यशालायाः द्वितीयसत्रस्य विशेषवक्ता डॉक्टर बलदेवानंद सागरः सरलमानकसंस्कृतस्य स्वरूपम् इति विषयम् उपस्थापितवान्। कार्यशालायाः तृतीयसत्रे विशेषवक्ता डॉक्टर प्रमोद कुमार शर्मा सरलमानकसंस्कृतस्य अभ्यासम् अकारयत्। एतस्याः चतुर्थे अन्तिमे च सेंट स्टीफेन्स महाविद्यालयस्य संस्कृतविभागस्य अध्यक्षः प्रोफेसर आशुतोष दयाल माथुरः सरलमानकसंस्कृतस्य क्रियान्वयनं प्रस्तुतवान्। तथापि संस्कृतभाषायां निहितानां ग्रन्थानां स्वाभाविकं संस्कृतमेव इत्यपि प्रतिपादितवान्। विमेन्स प्रीमियर लीग इत्यस्य अन्तिमा निर्णायिका च स्पर्धा ह्यः राजधान्याः नवदिल्ल्याः अरुण जेटली क्रीडाङ्गणे दिल्ली कैपिटल्स रॉयल चैलेंजर्स बेंगलुरु इत्येतयोः दलयोः मध्ये क्रीडिता। तत्र रॉयल चैलेंजर्स बेंगलुरु दलेन दिल्ली कैपिटल्स दलम् 8 स्तोभैः पराभूतम्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।